नमो भगवते वासुदेवाय। अथ षोडशोऽध्यायः। श्रीशुक उवाच विलोक्य दूषितां कृष्णां कृष्णः कृष्णहीना विभुः तस्या विशुद्धिमन्विच्छन् सर्पं तमुदवासयत्। राजोवाच कथमन्तर्जले गाधे न्यगृह्णाद् भगवानहिं स वै बहुयुगावासं यथासीद्विप्रकथ्यताम्। ब्रह्मन् भगवतस्तस्य भूम्नः स्वच्छन्दवर्तिनः गोपालोदारचरितं कस्तृप्येतामृतं जुषन्। श्रीशुक उवाच कालिन्द्यां कालियस्यासीद् ध्रदः कश्चिद् विषाग्निना श्रप्यमाणपया यस्मिन् पतन्त्युपरिगाः खगाः। विप्रुष्मता विशोदोर्मि मारुतेनाभिमर्शिताः म्रियन्ते तीरगायस्य प्राणिनः स्थिरजङ्गमाः। तं चण्डवेगविषवीर्यमवेक्षतेन दुष्टां नदीं च खलसंयमनावतारः। कृष्णः कदम्बमधिरुह्य ततोऽतितुङ्गमास्फोट्यगाढरसनो न्यपतद्विशोदे। सर्पह्रदः पुरुषसारनिपातवेग संक्षोभितोरगविशोच्छ्वसिताम्बुराशिः। परयकप्लुतो विषकषाय विभीषणोर्मिर्धावन् धनुः शतमनन्तबलस्य किं तत् तस्य हृदे विहरतो भुजदण्डघूर्ण वार्घोषमङ्गवरवारणविक्रमस्य। आश्रुत्य तत्स्वसदनाभिभवं निरीक्ष्य चक्षुः स्रवाः समसरत्तदमृश्यमाणः। तं प्रेक्षणीयसुकुमारघनावदातं श्रीवत्सपीतवसनं स्मितसुन्दरास्यं क्रीडन्तमप्रतिभयं कमलोदराङ्घ्रिं सन्दस्यमर्मसुरुषा भुजया चछाद। तं नागभोगपरिवीतमदृष्टचेष्ट मालोक्य तत्प्रियसखाः पशुपाभृशार्ताः। कृष्णेऽर्पितात्मसुहृदर्थकलत्रकाम दुःखानुशोकभयमूढधियो निपेतुः। गावो वृषावत्सतरयः क्रन्दमानाः सुदुःखिताः कृष्णेऽन्यस्ते क्षणाभीता रुदत्यैव तस्थिरे। अथ व्रजे महोत्पातास्त्रिविधा ह्यतिदारुणाः उत्पेतुर्भुवि दिव्यात्मन्यासन्नभयशंसिनः। तानालक्ष्यभयोद्विग्ना गोपानन्दपुरोगमाः विना रामेण गाः कृष्णं ज्ञात्वा चारयितुं गतं। तैर्दुर्निमित्तैर्निधनं मत्वा प्राप्तमतद्विदः तत्प्राणास्तन्मनस्कास्ते दुःखशोकभयातुराः। आबालवृद्धवनिताः सर्वेऽङ्गपशुवृत्तयः निर्जग्मुर्गोकुलाद्दीनाः कृष्णदर्शनलालसाः। तांस्तथा कातरान् वीक्ष्य भगवान् माधवो बलः प्रहस्य किञ्चिन्नोवाच प्रभावज्ञोऽनुजस्य सः। तेऽन्वेषमाणा दयितं कृष्णं सूचितया पदैः भगवल्लक्षणैर्जग्मुः पदव्या यमुनातटं। ते तत्र तत्राब्जयवाङ्कुशासनि ध्वजोपपन्नानि पदानि विस्पतेः। मार्गे गवामन्यपदान्तरान्तरे
निरीक्ष्यमाणा ययुरङ्गसत्वराः अन्तर्हृदे भुजगभोगपरीतमारात् कृष्णं निरीहमुपलभ्य जलाशयान्ते गोपांश्च मूढधिषणान् परितः पशूंश्च सङ्क्रन्दतः परमकस्मलमापुरार्ताः गोप्योऽनुरक्तमनसो भगवत्यनन्ते तत्सौहृदस्मितविलोकगिरः स्मरन्त्यः ग्रस्ते हि न प्रियतमे भृशदुःखतप्ताः शून्यं प्रियव्यतिहृतं ददृशुस्त्रिलोकम् ताः कृष्णमातरमपत्यमनुप्रविष्टां तुल्यव्यथाः समनुगृह्य शुचः स्रवन्त्यः तास्ताव्रजप्रियकथाः कथयन्त्यासन् कृष्णाननेऽर्पितदृशो मृतकप्रतीकाः कृष्णप्राणान् निर्विशतो नन्दादीन् वीक्षतं ह्रदं प्रत्यषेधत्स भगवान् रामः कृष्णानुभाववित् इत्थं स्वगोकुलमनन्यगतिं निरीक्ष्य सस्त्रीकुमारमतिदुःखितमात्महेतोः आज्ञाय मर्त्यपदवीमनुवर्तमानः स्थित्वा मुहूर्तमुदतिष्ठदुरङ्गबन्धात् तत्प्रथ्यमानवपुषा व्यथितात्मभोगस्त्यक्तोन्नमय्य स्वफणान् भुजङ्गः तस्थौ श्वसन् श्वसनरन्ध्रविषाम्बरीश स्तब्धे क्षणोल्मुखमुखो हरिमीक्षमाणः तं जिह्वया द्विशिखया परिलेलिहानं द्वे सृक्किणीहति करालविषाग्निदृष्टिं क्रीडन्नमुं परिससार यथा खगेन्द्रो बभ्रामसोऽप्यवसरं प्रसमीक्ष्यमाणः एवं परिभ्रमहतौजसमुन्नतां स मानम्य तत्पृथुशिरः स्वधिरूढाद्यः तन्मूर्धरत्ननिकरस्पर्शातिताम्र पादाम्बुजोऽखिलकलादिगुरुर्ननर्त तं नर्तुमुद्यतमवेक्ष तदा तदीय गन्धर्वसिद्धसुरचारणदेवबध्वः प्रीत्या मृदङ्गपणवानकवाद्यगीत पुष्पोपहारनुतिभिः सहसोपसेदुः यद्यच्छिरो न नमतेऽङ्गशतैकशीर्षणस्तत्तन्ममर्दखरदण्डधरोऽङ्घ्रिपातैः क्षीणायुषो भ्रमत उल्बणमास्यतोऽश्रिं नस्तो वमन्परमकश्मलमापनागः तस्याक्षिभिर्गरलमुद्वमतः शिरस्सु यद्यत्समुन्नमति निःश्वसतोरुषोच्चैः नृत्यन् पदानुनमयन् दमयां बभूव पुष्पैः प्रपूजित इवेह पुमान् पुराणः तच्चित्रताण्डवविरुग्णफणतपत्रो रक्तं मुखैरुरुवमन् नृपभग्नगात्रः स्मृत्वा चराचरगुरुं पुरुषं पुराणं नारायणं तमरणं मनसा जगाम कृष्णस्य गर्भजगतोऽतिभरावसन्नं पार्ष्णिप्रहारपरिरुग्णफणातपत्रं दृष्ट्वा हि माद्यमुपसेदुरमुष्य पत्न्या आर्ताः श्लथद्वसनभूषणकेशबन्धाः तास्तं सुविघ्नमनसोऽथ पुरस्कृतार्भाः कायं निधाय भुवि भूतपतिं प्रणेमुः साध्व्यः कृताञ्जलिपुटाः समलस्य भर्तुर्मोक्षेप्सवः शरणदं शरणं प्रपन्नाः नागपत्न्यौचुः न्याय्यो हि दण्डः कृतकिल्बिषेऽस्मिंस्तवावतारः खलनिग्रहाय
रिपोः सुतानामपि तुल्यदृष्टेर्धत्सेदमं फलमेवानुशंसन् अनुग्रहोऽयं भवतः कृतो हि नो दण्डो सतां ते खलु कल्मषापः यद्दण्डसूकत्वममुष्य देहिनः क्रोधोऽपि तेऽनुग्रह एव सम्मतः तपः सुतप्तं किमनेन पूर्वं निरस्तमानेन च मानदेन धर्मोऽथवा सर्वजनानुकम्पया यतो भवान् स्तुष्यति सर्वजीवः कस्यानुभावोऽस्य न देव विद्महे तवाङ्घ्रिरेणुस्पर्शाधिकारः यद्वाञ्छया श्रीर्ललनाचरत्तपो विहाय कामान् सुचिरं धृतव्रता न नाकपृष्ठं न च सार्वभौमं न पारमेष्ठ्यं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा वाञ्छन्ति यत्पादरजः प्रपन्नाः तदेष नाथापदुरापमन्यैस्तमोजनिः क्रोधवशोऽप्यहीशः संसारचक्रे भ्रमतः शरीरिणो यदिच्छतः स्याद्विभवः समक्षः नमस्तुभ्यं भगवते पुरुषाय महात्मने भूतावासाय भूताय पराय परमात्मने ज्ञानविज्ञाननिधये ब्रह्मणेऽनन्तशक्तये अगुणाय विकाराय नमस्ते प्राकृताय च कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तदुपद्रष्ट्रे तत्कर्त्रे विश्वहेतवे भूतमात्रेन्द्रियप्राण मनोबुद्ध्याशयात्मने त्रिगुणेनाभिमानेन गूढस्वात्मानुभूतये नमोऽनन्ताय सूक्ष्माय कूटस्थाय विपश्चिते नानावादानुरोधाय वाच्यवाचकशक्तये नमः प्रमाणमूलाय कवये शास्त्रयोनये प्रवृत्ताय निवृत्ताय निगमाय नमो नमः नमः कृष्णाय रामाय वसुदेवसुताय च प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः नमो गुणप्रदीपाय गुणात्मच्छादनाय च गुणवृत्त्युपलक्ष्याय गुणद्रष्ट्रे स्वसंविदे अव्याकृतविहाराय सर्वव्याकृतसिद्धये ऋषिकेश नमस्तेऽस्तु मुनये मौनशीलिने परावरगतिज्ञाय सर्वाध्यक्षाय ते नमः अविश्वाय च विश्वाय तद्द्रष्ट्रेस्य च हेतवे त्वं ह्यस्य जन्मस्थितिसंयमान् प्रभो गुणैरनीहो कृतकालशक्तिधृक् तत्तत्स्वभावान् प्रतिबोधयन् सतः समीक्षया मोघविहार ईहसे तस्यैव ते मूस्तनवस्त्रिलोक्यां शान्ता अशान्ता उत मूढयोनयः शान्ताः प्रियास्ते ह्यधुना वितुं सतां स्थातुश्च ते धर्मपरीप्सये हतः अपराधः सकृद्भर्त्रा सोढव्यः स्वप्रजाकृतः क्षन्तुमर्हसि शान्तात्मन् मूढस्य त्वामजानतः अनुगृह्णीस्व भगवन् प्राणान् त्यजति पन्नगः स्त्रीणां नः साधु शोच्यानां पतिः प्राणः प्रदीयतां विधेहि ते किङ्करीण मनुष्ठेयं तवाज्ञया यच्छ्रद्धयानुतिष्ठन् वै मुच्यते सर्वतो भयात् श्रीशुक उवाच
इत्थं सनागपत्नीभिर्भगवान् समभिष्टुतः मूर्छितं भग्नशिरसं विससर्जाङ्घ्रिकुट्टनैः प्रतिलब्धेन्द्रियप्राणः कालियः सनकैर्हरिं कृच्छ्रात् समुच्छ्वसन् दीनः कृष्णं प्राह कृताञ्जलिः। कालिय उवाच वयं खलाः सहोत्पत्त्या तामसा दीर्घमन्यवः स्वभावो दुस्त्यजो नाथ लोकानां यदसद्ग्रहः त्वया सृष्टमिदं विश्वं धातर्गुणविसर्जनं नानास्वभाववीर्यौजो योनिबीजाशयाकृति वयं च तत्र भगवन् सर्पा जात्युरुमन्यवः कथं त्यजामस्त्वन्मायां दुस्त्यजां मोहिताः स्वयं भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वरः अनुग्रहं निग्रहं वा मन्यसे तद्विधेहिनः। श्रीशुक उवाच इत्याकर्ण्यवचः प्राह भगवान् कार्यमानुषः नात्र स्थेयं त्वया सर्प समुद्रं याहि माचिरं स्वज्ञात्यपत्यदाराढ्यो गोनृभिर्भुज्यतां नदी य एतत् संस्मरेन्मर्त्यस्तुभ्यं मदनुशासनं कीर्तयन्नुभयोः सन्ध्योर्न युष्मद्भयमाप्नुयात् योऽस्मिन् स्नात्वा मदाक्रीडे देवादींस्तर्पयेज्जलैः उपोष्य मां स्मरन्नर्चेत् सर्वपापैः प्रमुच्यते। द्वीपं रमणकं हित्वा ह्रदमेतमुपाश्रितः यद्भयात् ससुपर्णस्त्वां नाद्यान्मत्पादलाञ्छितम्। श्रीशुक उवाच एवमुक्तो भगवता कृष्णेनाद्भुतकर्मणा तं पूजयामास मुदा नागपत्न्यश्च सादरं दिव्याम्बरस्रङ्मणिभिः परार्ध्यैरपि भूषणैः दिव्यगन्धानुलेपैश्च महत्योत्पलमालया पूजयित्वा जगन्नाथं प्रसाद्य गरुडध्वजं ततः प्रीतोऽभ्यनुज्ञातः परिक्रम्याभिवन्द्यतं सकलत्र सुहृत्पुत्रो द्वीपमब्धेर्जगामः तदेव सामृतजला यमुना निर्विषाभवत् अनुग्रहाद् भगवतः क्रीडामानुषरूपिणः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कालीयमोक्षणं नाम षोडशोऽध्यायः।